स्वागतं सर्वेभ्यः. We will begin the class. गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो. The revision of the Dhyana shlokas will be done by Soumya. The first two verses you can revise. You are on mute. Please unmute and start. जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि. धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम् वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्. श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात्. Good. We will move on to chanting, learning to chant. Shloka number 3. The first skandha, third verse. Mahati, you can repeat after me. निगमकल्पतरोः गलितं फलं शुकमुखात् अमृतद्रव संयुतं पिबत भागवतं रसमालयं मुहुरहो रसिकाः भुवि भावुकाः निगमकल्पतरोः गलितं फलं शुकमुखात् अमृतद्रव संयुतं पिबत भागवतं रसमालयं मुहुरहो रसिकाः भुवि भावुकाः निगमकल्पतरोः
निगमकल्पतरोः निगमकल्पतरोः गलितं फलं गलितं फलं गलितं फलं निगमकल्पतरोर्गलितं फलम् निगमकल्पतरोर्गलितं फलं निगमकल्पतरोर्गलितं फलम् शुकमुखादमृतद्रवसंयुतम् शुकमुखादमृतद्रवसंयुतं शुकमुखादमृतद्रवसंयुतम् पिबत भागवतम् पिबत भागवतं पिबत भागवतं रसमालयम् रसमालयं रसमालयं पिबत भागवतं रसमालयम् पिबत भागवतं रसमालयं पिबत भागवतं रसमालयं मुहुरहो रसिकाः मुहुरहो रसिकाः मुहुरहो रसिकाः भुवि भावुकाः भुवि भावुकाः भुवि भावुकाः मुहुरहो रसिका भुवि भावुकाः मुहुरहो रसिका भुवि भावुकाः मुहुरहो रसिका भुवि भावुकाः Repeat the whole verse twice. निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः. Very good. We'll move on to the next verse. So these three verses that we saw, we will keep them as dhyana shlokas for every class, and I will be reciting them in every class going forward. From here on, today we begin with the first stuti. The course is named Panchastutis. The first stuti is Kunti Stuti. So we begin with the Kunti Stuti. As we saw in the last class, the Bhagavatam has 12 skandhas. So this Kunti Stuti comes in the first skandha, 8th adhyaya. And hence the number you see in the verse, it is 1.8.18. So in the 8th adhyaya, the Stuti begins in the 18th verse. So those of you who have the books can turn to the 8th chapter and go to the 18th verse. That is where it begins. It begins with Kuntyuvacha as is shown on the slide. So we will begin with this verse. Saumya Bhagini, you can repeat after. Kunti Uvacha. Kunti Uvacha. Kunti Uvacha. Kuntyuvacha. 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 Namasye Purushantvaadyam. Namasye Purusham Tvadyam. Namasye Purusham Tvadyam. Ishvaram. Ishwaram. Ishwaram. Prakriteh param. Prakriteh param. Prakriteh param. Alakshyam. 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 Sarvabhutanam. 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 Antarbahihi. Antarbahihi. Antarbahihi.
अवस्थितम् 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 नमस्ये पुरुषम् नमस्ये पुरुषम् नमस्ये पुरुषम् त्वाद्यम् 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 ईश्वरम् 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 प्रकृतेः परम् प्रकृतेः परम् प्रकृतेः परम् अलक्ष्यम् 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 सर्वभूतानां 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 अन्तर्बहिः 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 अवस्थितम् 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 कुन्त्युवाच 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 नमस्ये पुरुषं त्वाद्यम् नमस्ये पुरुषं त्वाद्यम् नमस्ये पुरुषं त्वाद्यम् ईश्वरं प्रकृतेः परम् ईश्वरं प्रकृतेः परम् ईश्वरं प्रकृतेः परम् अलक्ष्यं सर्वभूतानाम् अलक्ष्यं सर्वभूतानाम् अलक्ष्यं सर्वभूतानाम् अन्तर्बहिरवस्थितम् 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 कुन्त्युवाच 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 नमस्ये पुरुषं त्वाद्यमीश्वरं प्रकृतेः परम् नमस्ये पुरुषं त्वाद्यमीश्वरं प्रकृतेः परम् नमस्ये पुरुषं त्वाद्यमीश्वरं प्रकृतेः परम् अलक्ष्यं सर्वभूतानामन्तर्बहिरवस्थितम् अलक्ष्यं सर्वभूतानामन्तर्बहिरवस्थितम् अलक्ष्यं सर्वभूतानामन्तर्बहिरवस्थितम् होल् श्लोक ट्वैस् कुन्त्युवाच नमस्ये पुरुषं त्वाद्यमीश्वरं प्रकृतेः परम् अलक्ष्यं सर्वभूतानामन्तर्बहिरवस्थितम् कुन्त्युवाच नमस्ये पुरुषं त्वाद्यमीश्वरं प्रकृतेः परम् अलक्ष्यं सर्वभूतानामन्तर्बहिरवस्थितम् Good. Next verse we will move on to Samhita. You can repeat after. मायाजवनिका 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 छन्नं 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 अज्ञा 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 अधोक्षजम् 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 अव्ययम् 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 न लक्ष्यसे न लक्ष्यसे न लक्ष्यसे मूढदृशा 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 नटः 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 नाट्यधरो यथा नाट्यधरो यथा नाट्यधरो यथा मायाजवनिका मायाजवनिका
जवनिका छन्नं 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 अज्ञाधोक्षजम् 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 अव्ययम् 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 न लक्ष्यसे मूढदृशा न लक्ष्यसे मूढदृशा न लक्ष्यसे मूढदृशा नटो नाट्यधरो यथा नटो नाट्यधरो यथा नटो नाट्यधरो यथा मायाजवनिकाच्छन्नम् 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 अज्ञाधोक्षजमव्ययम् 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 न लक्ष्यसे मूढदृशा न लक्ष्यसे मूढदृशा न लक्ष्यसे मूढदृशा नटो नाट्यधरो यथा नटो नाट्यधरो यथा नटो नाट्यधरो यथा मायाजवनिकाच्छन्नम् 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 in that javanikachannam, both the alpa prana cha and the mahaprana cha should be heard. So say it as javanikachannam. जवनिकाच्छन्नम् Now the whole line. मायाजवनिकाच्छन्नम् मायाजवनिकाच्छन्नम् अज्ञाधोक्षजमव्ययम् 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 मायाजवनिकाच्छन्नमज्ञाधोक्षजमव्ययम् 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 न लक्ष्यसे मूढदृशा न लक्ष्यसे मूढदृशा न लक्ष्यसे मूढदृशा नटो नाट्यधरो यथा नटो नाट्यधरो यथा नटो नाट्यधरो यथा न लक्ष्यसे मूढदृशा नटो नाट्यधरो यथा न लक्ष्यसे मूढदृशा नटो नाट्यधरो यथा न लक्ष्यसे मूढदृशा नटो नाट्यधरो यथा full verse twice मायाजवनिकाच्छन्नमज्ञाधोक्षजमव्ययम् न लक्ष्यसे मूढदृशा नटो नाट्यधरो यथा मायाजवनिकाच्छन्नमज्ञाधोक्षजमव्ययम् न लक्ष्यसे मूढदृशा नटो नाट्यधरो यथा very good. These 5 verses I will recite now together. Om जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदन्तापत्रयोन्मूलनम्
श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। कुन्त्युवाच नमस्ये पुरुषं त्वाद्यम् ईश्वरं प्रकृतेः परम् अलक्ष्यं सर्वभूतानामन्तर्बहिरवस्थितम्। कुन्त्युवाच नमस्ये पुरुषं त्वाद्यमीश्वरं प्रकृतेः परम् अलक्ष्यं सर्वभूतानामन्तर्बहिरवस्थितम्। मायाजवनिकाच्छन्नमज्ञाधोक्षजमव्ययम् न लक्ष्यसे मूढदृशा नटो नाट्यधरो यथा।